अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभोः धर्मपथान् कृपाश्रमी गुरुर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलान् कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्म्यमुत्य स्वधर्म्यमुत्सृज्य तया समारमन् अधर्मकारी दशमी भवान् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करान् स्त्रीन् विलक्षयन् धिया पुरामनाक्त्वत् स्मृतिवासना बला जुहावनारायण नामकं सुतम् दुराशयस्यापि तदत्वनित्यतत्त्वदीयनामाक्षरमात्रमवैभवात् पुरोभिपेतुर्भवदीयपशधा चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्तेज भवज्जनैस्तदा तदीयपापं निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽभिभूदन् श्रुतिस्मृतिभ्यो विहिता व्रतादयः पुनन्ति पापं लुनन्ति वासनम् अनन्तसेवा तु निकृन्तत्वयिम् इति प्रभो त्वत्पुरुषा भवाशिरे अनेन भूजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहिन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा भवाशिरे नृणानबुद्ध्यापि मुकुन्दकीर्तनं दहत्यगौघान् महिमास्य तादृशः यथाग्निरेधांसि यतौषधं घतान् इति प्रभो त्वत्पुरुषा भवाशिरे इति ऋतैर्याम्यभटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पथिं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः स्वतङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकम् चक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्न परो हि दक्षः त्वत्सेवनौ व्यथितसर्गविवृत्तिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं ददिततां च वधूमसिग्नी तस्मात् न जास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये सममोच शापम् भक्तोत्तमश्चिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः
पुत्राग्रही नृपतिरङ्गरसः प्रभावात् लब्धैकपुत्रमत तत्र हते सपत्नी सङ्गैरमुह्यतवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श सुतस्य जीवम् कस्मास्मि कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चनविदौ नृपतिन्ययुङ्क्त स्तोत्रम् च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननुते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रि क्लब्ध्वाप्यकुण्ठमतिरन्ववच्छद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगुणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोधदाथ त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणम् तव सुन्दरेभिः सङ्गातिरेकरहितो ललितम् चचार अत्यन्तसङ्गविलयाय भवत्पृनुन्नः नूनं स्वरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्गकृतवल्लभमङ्गजारीं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वम निःसम्भ्रमस्त्वयमयाचितः शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ति त्वत्सेवनेन तितिरिन्द्रवधूद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्तमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेयपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।